देवी सूक्तम् ऋग्वेदसंहिता मण्डलं दशम अष्टकम् अष्ट सूक्तम् पञ्चविंशत्युत्तरशत ॐ अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो बिभर्म्यहमीन्द्राग्नी अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहं त्वष्टा आरमुतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्री सङ्गमनि वसूनां चिकितुषी प्रथमा यज्ञियानां तां मा देवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्तीं मया सोऽन्नमत्ति यो विपश्यति यः प्राणिति ययीं शृणोत्युक्तम् अमन्तवोमान्तौ पक्ष्यन्ति श्रुधिश्रुतश्रद्धिवं ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे शरवे हन्तवाऊ अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे ततो वितिष्ठे भुवनानो विश्वोतामोऽन्द्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवापरयेना पृथिव्यै तावती महिना सम्बभूव ॐ शान्ति शान्ति शान्तिः।